श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरि ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिरऋतो माघमासे कृष्णपक्षे अद्य एकादश्यां तिथौ वासराद्वासरस्तु भार्गववासरे अदिदिवसनक्षत्रे मूलानक्षत्रे महानक्षत्रे धनिष्ठानक्षत्रे मकरस्थिते श्रीसूर्ये धनस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु वज्रनामयोगे बाळवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राद्धरते पापं योगाद्रोगनिवारणं करणात् कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन्नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम। स्वस्ति।